राजस्थान राज्ये प्रत्याशिनां नामाङ्कनाय अद्य अस्ति अन्तिमं दिनं। तत्रैव श्वः आयोक्ष्यमाणेभ्यः छत्तीसगढ़ राज्यस्य 20 विधानसभासनेभ्यः, मिजोरम राज्यस्य च सर्वेभ्यः 40 विधानसभासनेभ्यः मतदानव्यवस्थायै प्रस्थास्यन्ति निर्वाचनायोजनदलानि। छत्तीसगढ़ राज्यस्य जशपुर रायगढ़ विधानसभा क्षेत्रयोः अद्य नैर्वाचनिकीं प्रचारयात्रां करिष्यति जेपी नड्डा। तत्रैव मध्यप्रदेशे मुंगावली स्थाने जनसभां कुर्यात्। बीएसपी इति दलस्य प्रमुखा मायावती। प्रियंका गांधी अपि धार इत्यत्र इंदौर नगरे च संभालयेत् कांग्रेस दलीयं प्रचारकार्यम्। दिल्ल्यां राष्ट्रिय राजधानी क्षेत्रे च प्रदूषण स्थितिः निकृष्टा। चतुर्थस्तरात्मकः प्रबन्धः प्रायोजितः। ट्रक यानादीनां प्रवेशः साम्प्रतं पिनद्धः। छात्रेभ्यः अध्यन्तर्जालकक्षाणां तावत् कृतम् आयोजनम्। संयुक्त राज्य अमेरिकीयः विदेशमन्त्री एंटनी ब्लिंकन इत्यसौ अद्य तुर्कीये देशे गाजा क्षेत्रीय संघर्षमालक्ष्य स्वसमकक्षीयेण सह करिष्यति संवादम्। अतः पूर्वम् इराक देशे अपि ब्लिंकन इत्येषः इस्राएल हमास संघर्ष विरामाय चर्चितवान् आसीत्। महिला वर्गीयायाम् एशियन हॉकी चैंपियंस ट्रॉफी इति चषक प्रतियोगितायां भारतेन रचितः इतिहासः। रांची नगरे क्रीडिते द्वन्द्वे जापान दलं 4-0 इति गोलाङ्कान्तरालेन पराजित्य अर्जितं कीर्तिमानम्। क्रिकेट विश्व चषक प्रतियोगितायाम् अद्य दिल्ल्यां भविष्यति श्रीलंका बांग्लादेशयोः क्रीडा। ह्यः क्रीडिते द्वन्द्वे भारतीय दलेन 43-200 धावनाङ्कैः पराभूतं दक्षिणाफ्रीकादलम्। अभिवादये, अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। राजस्थान विधानसभा निर्वाचनार्थं प्रत्याशिनां नामाङ्कनार्थम् अद्य अन्तिमः दिवसः अस्ति। राज्ये 200 विधानसभा क्षेत्राणि सन्ति। निर्वाचनार्थं भाजपा कांग्रेस दलयोः मध्ये मुख्य संघर्षः अस्ति। तत्र सर्वाणि राजनीतिकदलानि स्वप्रत्याशिनामाङ्कनार्थं तत्र अन्तिमं क्षणं यावत् विचारमन्थनं कुर्वन्ति। अद्य जोधपुरस्य सरदारपुरा विधानसभा क्षेत्रात् कांग्रेस दलस्य प्रत्याशी मुख्यमंत्री अशोक गहलोतः स्वनामाङ्कनं कुर्यात्। तदीय समर्थने कांग्रेस दलस्य राष्ट्रीय अध्यक्षः मल्लिकार्जुन खड़गेः उम्मेद क्रीडाङ्गणे जनसभाम् अपि एकाम् अद्य सम्बोधयेत्। राजस्थान राज्ये तावत् अशोक गहलोतः स्वप्रशासनस्य उपलब्धिजातं परिगणयन् अस्ति। अपरत्र भाजपादलपक्षतः तदीय प्रशासनस्य वैफल्यं परिगण्यमानम् अस्ति। छत्तीसगढ़ राज्ये श्वः अर्थात् नवंबर मासस्य 7 दिनाङ्के प्रथमचरणपरं मतदानम् आयोजितं स्यात्। तत्र 20 विधानसभा क्षेत्रेषु मतदानं समायोज्येत। मिजोरम विधानसभा निर्वाचनार्थं प्रचारकार्यं ह्यः सायम् अवरुद्धम् अभवत्। सर्वाणि अपि राजनीतिकदलानि निर्दलीय प्रत्याशिनः च मतदातृवर्गं स्वस्वपक्षे समानेतुं यथा सामर्थ्यं प्रयासम् अकुर्वन्। राष्ट्रियदलानां नेतारः स्वस्वदलस्य प्रत्याशिभ्यः प्रचाराभियाने सम्मिलिताः अभवन्। ध्यातव्यमस्ति यत् मिजोरम राज्ये सर्वेषां विधानसभासनार्थं नवंबर मासस्य 7 एव दिनाङ्के मतदानम् आयोज्येत। प्रधानमन्त्री निर्वाचनार्थं सज्जाय मिजोरम राज्याय सन्दिष्टवान् यत् पूर्वोत्तर राज्यानां विकासाय गत 9 वर्षेषु सम्पर्कान्तरविकासक्षेत्रयोः अस्माभिः महता परिमाणेन कार्यं कृतमस्ति। सः अवदत् यत् राजधानी नवदिल्ली इदानीं पूर्वोत्तरवर्ति राज्यानां द्वारभूतम् एव अस्ति। प्रधानमन्त्रिणा आश्वासनमपि प्रदत्तं यत् तस्य प्रशासनस्य एक एव मन्त्रः अस्ति, सबका साथ सबका विकास इति, अर्थात् समेषां सहभागः समेषां विकासः च। हमारा मंत्र सबका साथ सबका विकास है। हम वंचितों को वरीयता देते हैं।
मिजोरम के जो जिले विकास में बहुत ज्यादा पीछे रह गए थे, उनके लिए भी हमने विशेष अभियान चलाया। मामित जिले में एस्पिरेशनल डिस्ट्रिक्ट प्रोग्राम की सफलता जिला स्तर पर हमारे विकास के संकल्प का सबसे बड़ा प्रमाण है। अब मामित विकास के अनेक पैरामीटर्स पर दूसरे जिलों से भी अच्छा कर रहा है। प्रधानमंत्री गतदिने मध्यप्रदेशस्य खण्डवा स्थाने निर्वाचनिकीं जनसभाम् अपि सम्बोधितवान्। कांग्रेस दलं भृशम् आलोचयन् प्रधानमन्त्री उक्तवान्, कांग्रेस दलेन कदापि देशस्य चिन्ता न कृता इति। डॉक्टर मंगलम स्वामीनाथन प्रतिष्ठानेन ऐषमः उत्कृष्टता पुरस्काराणां घोषणा कृता अस्ति। प्रतिष्ठानेन एतेन विज्ञानक्षेत्रे राष्ट्रिय राजनीतिक विमर्शे च उत्कृष्ट प्रतिवेदन प्रस्तुत्यर्थम् ऐषमः अनुसंधान विज्ञान प्रौद्योगिकी श्रेण्यां डीडी न्यूज इत्यस्य वरिष्ठः प्रवाचकः वार्ताहरः अशोक श्रीवास्तवः डॉक्टर मंगलम स्वामीनाथन राष्ट्रिय पुरस्कारार्थं चितः अस्ति। अवधातव्यमस्ति यत् प्रतिष्ठानमेतत् प्रतिवर्षं 6 क्षेत्रेषु एतं पुरस्कारं प्रयच्छति, यदन्तर्गतं 1 लाख रूप्यकाणां पुरस्कारराशिः, स्मृतिचिह्नं, प्रशस्तिपत्रं च समर्प्यन्ते। अशोक श्रीवास्तव इत्यस्मै एषः पुरस्कारः नवम्बर मासस्य 29 दिनाङ्के नवदिल्ल्यां प्रदास्यते। विदेश मंत्री डॉक्टर एस जयशंकरः गतसायं नवदिल्ल्यां भूटान नरेशं जिग्मे खेसर नामग्याल वांगचुक इत्येतम् अमिलत्। एस जयशंकरः एक्स इत्यस्मिन् जनसञ्चारपटले उक्तवान् यत् भारतं भूटानदेशस्य सतत विकासदृष्टेः समर्थनं करोति। सः उक्तवान् यत् तदीया एषा यात्रा घनिष्ठतायाः, अद्वितीयायाः च भारत-भूटान सहभागितायाः प्रमाणरूपा अस्ति। इतः पूर्वम् असम राज्यस्य प्रथमां त्रिदिवसीय यात्रां कृत्वा रविवासरे भूटान नरेशः दिल्लीम् आगतवान्, यत्र विदेशमन्त्री डॉक्टर एस जयशंकरः तदीयं भव्यं स्वागतं कृतवान्। गृहमन्त्रालयेन आयोजिते राष्ट्रिय जनजातीय युव विनिमयात्मके कार्यक्रमे राष्ट्रपति भवने राष्ट्रपति पदासीना द्रौपदी मुर्मू वर्या 200 युवजनान् सम्मिलितवती। स्वीय संबोधने राष्ट्रपतिः अवदत् यत् भारतस्य इतिहासः सुवर्णमयः आसीत्, भविष्यमपि समुज्ज्वलम् अस्ति इति। सा उक्तवती यत् एतादृशाः आदानप्रदानकार्यक्रमाः युवजनेभ्यः भारतस्य समृद्धेः, संस्कृतेः च विषये परिचयप्रदानार्थम् उत्तमाः अवसराः एव सन्ति इति। भारत का इतिहास स्वर्णिम था और भविष्य उज्जवल है। हमें अपने गौरवशाली इतिहास से प्रेरणा लेते हुए स्वर्णिम भारत का निर्माण करना है। 15 नवंबर को भगवान बिरसा मुंडा की जयंती को पूरा देश जनजातीय गौरव दिवस के रूप में मनाया है। इस अवसर अपने पूर्वजों पर गौरव करने तथा उनके मूल्यों और आदर्शों को आत्मसात करते हुए भारत को मजबूत करने का अवसर है। मुझे विश्वास है कि इस कार्यक्रम द्वारा अधिक से अधिक ग्रामीण युवा भारत की समृद्धि संस्कृति के से अवगत होंगे तथा लोकतांत्रिक व्यवस्था में उनकी आस्था और गहरी होगी। दिल्ली राष्ट्रिय राजधानी क्षेत्रं च वायु गुणवत्तादृशा गतदिवसान् इव एव प्रदूषणाधिक्यं साक्षात्करोति। प्रदूषणम् अवरोद्धुं चतुर्थस्तरात्मकः प्रबन्धः तावत् दिल्ल्यां प्रायोजितः अस्ति। स्वास्थ्याय एषा स्थितिः नूनम् अतीव चिन्त्या अस्ति, अतः अत्र ट्रक् यानादीनां प्रवेशः साम्प्रतं पिनिद्धः अस्ति। अतः स्थितिम् एताम् आलक्ष्य विद्यालयानाम् अपि अत्रत्यानां पिधानं प्रकल्पितमस्ति। अध्यन्तर्जालकक्षाणां तावत् आयोजनं प्रशासनेन समुपकल्पितम् अस्ति इति। संयुक्तराज्यामेरिकीयः विदेशमन्त्री एंटनी ब्लिंकन इत्यसौ
अंकारा नगरं प्राप्तः, यत्र असौ तुर्कीय देशस्य स्वसमकक्षं हकन फिदान इत्येतं सम्मिल्य गाजा क्षेत्रीय संघर्षमालक्ष्य संवादं कुर्यात्। ब्लिंकन इत्यस्य आगमनात् होराभ्यः पूर्वम् एव पैलेस्टीन समर्थक जनसभायां सम्मिलितैः जनैः संयुक्तराज्यामेरिकीय सैनिकानाम् आवासीय परिसरः आक्रान्तः। तत्र तावत् आरक्षिभिः वायुजलगतं बलं प्रयुज्य स्थितिः नियन्त्रिता। अन्ताराष्ट्रिय क्रिकेट परिषदः एकदिवसीय विश्व चषक प्रतियोगितायां भारतस्य विजयक्रमः अनारतं जायमानः अस्ति। ह्यः क्रीडिते द्वन्द्वे भारतीय दलेन दक्षिणाफ्रीकादलं 43,200 धावनाङ्कैः पराभूतम्। पूर्वं क्रीडता भारतेन विराट कोहली समर्जित 100 धावनाङ्क साहाय्येन 36,300 धावनाङ्काः अर्जिताः आसन्। परं रवीन्द्र जडेजा इत्यस्य विशेषतः कन्दुकक्षेपकौशलेन दक्षिणाफ्रीकादलं केवलान् 63 धावनाङ्कान् एव निर्मातुं समर्थम् अभवत्। एष विजयः तावत् भारतीयदलस्य अजस्रम् अष्टमः विजयः जातः। ध्यातव्यमस्ति यत् दलद्वयम् एव प्रतियोगितायाः उपान्त्यचक्रे प्रविष्टमस्ति, परम् एषा स्पर्धा दलद्वयाय एव पारस्परिकबलपरीक्षणस्य आसीत्, यत्र भारतेन स्वप्रभुत्वं दर्शितम्। अन्ताराष्ट्रिय क्रिकेट परिषदः एकदिवसीय विश्व चषक प्रतियोगितायाम् अद्य बांग्लादेशदलं श्रीलङ्कादलविरुद्धं सम्मुखं स्यात्। दलद्वयार्थम् एव एषा प्रतियोगिता स्मरणयोग्या न जाता, यतः दलद्वयम् एव प्रतियोगितायाम् एतस्याम् आद्य चतुर्थक्रमं यावत् स्वस्थानं सुनिश्चेतुं न शक्तवत् एव। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।